नमस्ते मित्राणि। अद्य वयम् अक्षराणां विषये पश्यामः। पूर्वं स्वराक्षराणि पठितवन्तः, व्यञ्जनाक्षराणि पठितवन्तः। तत्र किञ्चित् इतोपि ज्ञातव्यम् अस्ति। तत् दृष्ट्वा अनन्तरं संयुक्ताक्षराणि पठामः। पूर्णतया अक्षराणां पठनं भवति। गतवर्गे वयं क ख ग घ ङ कवर्गः चवर्गः टवर्गः टवर्गः पवर्गः या वा रा ला सर्वं पठितवन्तः च श स ह पर्यन्तम्। तत्र उच्चारणार्थं क इति वदामः। व्यञ्जनं नाम इक् इक् इग् इघ् इङ्। This is the real Vyanjanakshara. But for the sake of pronunciation, we have added a. Otherwise, it is very difficult. Therefore, ka, kha, ga, gha, ma. So in this way, we have learnt. So what is real Vyanjanakshara without Swarakshara? Swara Rahita Vyanjanam eva Vyanjanaksharam bhavati. Ik tatra a na yojayamah. Ik ik ig ig ing एवमेव यदस्ति स्वररहितम् अस्ति तद् व्यञ्जनाक्षरम्. So without adding the vowel, the consonant, the real consonant is ik ik ig ig ing. So these are all the real consonants, but for the sake of pronunciation we have added a. So now ka means ka ityukte ik plus a. How to write ik? First we write ka, adaha eka slanting stroke. Ik. The ucharana is ik. And then we add a. So if you combine these two sounds, we get the sound of ka. So ik is Vyanjanaksharam, a is Swaraksharam, ka is Swara Sahita Vyanjanaksharam. So Vyanjanakshara vowel ka. Similarly, we can add all other Swaraksharas, vowels. Samanam. Ik asti, ik plus a ka, ik plus a ka. Like that, we can add. How to write ka? We will see. The base letter is ka. We know how to write. Katham lekhaniyam. Vayam janimah. T likhamah. Ashta shayanasthiti kinchit kattu bhavati. Yatadeva ka. Adaha rekha. Ik. Anantaram a. For a, first step is a, and then we write t. So here we add a t. Atra t yojayamah. Ka base letter. Anantaram tatra t yojayamah. Idanim a. Ik plus a. Ka. Ka. And then ik plus e. E. Base letter ka. Left hand side vama bhage vamataha t. Upari eka setu chinnam, bridge. Eka bridge connecting t and ka.
दिस् इस् की। हौ टु कथं लिखामः? प्रथमं क लिखामः, बेस् लेटर्, आधारक्षरं क अस्ति, क लिखामः, वामतः टी लिखामः, द्वयं योजयामः, एक ब्रिड्ज् सेतु कुर्मः, एतदेव की। ह्रस्व अक्षरं की। इदानीं दीर्घ अक्षरं ई। प्रथमं बेस् लेटर् अस्ति क, दक्षिणतः टी लिखामः, उपरि सेतु चिह्नं, सेतु। वामतः अस्ति ह्रस्वाक्षरं की, दक्षिणतः टी लिखति, सेतु भवति, तदा ई दीर्घाक्षरं की। इदानीं क क कि की वयं जानीमः। अग्रिमं कु। इदानीं प्रथमं क लिखामः, आङ्ग्लभाषायां कमा इति वदामः किल, कमा स्थापयामः, पञ्चुयेशन् मार्क् मध्ये कमा इति आगच्छति, कमा, तद् किञ्चित् टिल्ट् कुर्मः, क अधः लिखामः, क अधः लिखामः, एतदेव कु, एतदेव कु। कु कथं लिखामः? क लिखामः, आङ्ग्लभाषायाम् अस्ति चिह्नम् अस्ति कमा इति चिह्नं, तत् किञ्चित् परिवर्तनं कुर्मः, पोसिशन् चेञ्ज् कुर्मः, क अधः लिखामः, एतदेव कु, इक् प्लस् उ, कु। इदानीं दीर्घाक्षरम्, अग्रिमं तु दीर्घाक्षरम् ऊ। क लिखामः, अधः पूर्वं शृङ्गं कृतवन्तः, फान्, तदेव किञ्चित् शेप् सैज़् न्यूनं कुर्मः, क अधः लिखामः, क अधः लिखामः, एतद् दीर्घाक्षरं कू। इदानीं क क कि की कु कू वयं जानीमः। अग्रिमाक्षरं किं? ऋ। इक् ऋ कृ। प्रथमम् आधारक्षरं बेस् अक्षरं क लिखामः, अधः सि, किञ्चित् स्माल् सैज़्, फाण्ट् सैज़् लघु, सि लिखामः, एतदेव कृ, तस्य उच्चारणं कृ। इदानीं दीर्घाक्षरं कृ, इक् ऋ कृ। प्रथमं क लिखामः, अधः उल्टा 3 अस्ति, उल्टा, क अधः उल्टा 3 लिखामः, एतदेव कृ। इदानीं क क कि की कु कू कृ कृ। अग्रिमाक्षरं किं? ये। इक् प्लस् ए के। प्रथमम् आधारक्षरं क लिखामः, बेस् लेटर् क, उपरि एकशृङ्गम्, उपरि एकशृङ्गं कुर्मः, एक हार्न् स्थापयामः, तत् के सौण्ड् भवति, के के भवति। के कथं लिखामः? प्रथमं क लिखामः, उपरि एकशृङ्गं स्थापयामः, एतदेव के के। अग्रिमाक्षरं किं? कै। प्रथमं क लिखामः, आधारक्षरमस्ति क, बेस् लेटर् अस्ति क, एकशृङ्गं स्थापयति, के भवति, शृङ्गद्वयं, टु हार्न्स्, द्वयं स्थापयति, तदा कै भवति, कै।
एकशृङ्गं स्थापयति सिंगल हॉर्न अस्ति के भवति, डबल हॉर्न अस्ति कै भवति। भेदम्, आर यू एबल टू डिफरेंशिएट के एंड कै? सिंगल हॉर्न ए साउंड भवति के, डबल हॉर्न भवति तदा कै ऐ साउंड भवति। अग्रिमाक्षरम् ओ। ओ तत्र ओ कथं लिखामः? दीर्घाक्षरम् आ लिखामः, एक शृङ्गं स्थापयामः, तदेव अस्माकं क्लू अस्ति। क दीर्घाक्षरं का, उपरि एक शृङ्गम्, एतदेव को। ओ निमित्तम् आ लिखामः, एक शृङ्गं स्थापयामः, समानम् अत्र का लिखामः, एक शृङ्गं स्थापयामः, को को भवति। को निमित्तं प्रथमं किं लिखामः? क दीर्घाक्षरं का, तस्य उपरि एकं शृङ्गं स्थापयामः, एतदेव को। अनन्तरम् अन्तिमाक्षरं किम्? औ पठितवन्तः किल? औ कथं लिखामः? आ लिखामः, शृङ्गद्वयं स्थापयामः, एवमेव का आधाराक्षरं बेस् लेटर् अस्ति, क दीर्घाक्षरं करोति का, शृङ्गद्वयं, शृङ्गद्वयम्, एकं द्वे, शृङ्गद्वयं स्थापयति, औ कौ इति भवति। कौ कथं लिखामः? क का दीर्घाक्षरं का लिखामः, उपरि शृङ्गद्वयं लिखामः, एतत् कौ। उच्चारणं किं? कौ। अत्र एकवारं पुनः परिशीलनं कुर्मः। पश्यतु, ओ औ द्वयोः कथं लेखनम्? आ उपरि एकशृङ्गम्, ओ आ उपरि शृङ्गद्वयम्, एवमेव बेस् लेटर् लिखति, दीर्घाक्षरं करोति, का लिखति, एकशृङ्गं स्थापयति, किं भवति? को भवति। शृङ्गद्वयं स्थापयति, कौ भवति। इदानीं ह्रस्वाक्षरं क लिखति, उपरि एकशृङ्गं स्थापयति, ह्रस्वाक्षरं क, ए तत्र ए ह्रस्वाक्षरं का लिखति, उपरि एकशृङ्गं करोति, तदा किं भवति? के भवति। शृङ्गद्वयं स्थापयति, कै भवति, कै, के कै। क ह्रस्वाक्षरम्, एकशृङ्गमस्ति के, शृङ्गद्वयमस्ति कै। दीर्घाक्षरं का, एकशृङ्गमस्ति को, शृङ्गद्वयम् अस्ति कौ। आतः औ पर्यन्तम् उच्चारणनिमित्तं व्यञ्जनसहितं यदा योजयामः कथं लेखनम् इति पठितवन्तः। अनन्तरम् अनुस्वारस्य उपयोगः, विसर्गस्य उपयोगः कथं? क लिखति, उपरि एक बिन्दु स्थापयति,
अनुस्वारस्य उच्चारणं क इं कम् इति भवति। क उपरि बिन्दुः अस्ति अनुस्वारः, तदा उच्चारणं कम् इति भवति। अग्रिमं किं? विसर्गः। क अस्ति, समीपे बिन्दुद्वयं विसर्गं स्थापयति, तदा अ अह क कः इति उच्चारणं भवति। अतः वयम् एतावत्पर्यन्तं किं किं पठितवन्तः? क क इ ई कु ऊ कृ कृ के कै को कौ कं कः। एवमेव अन्य व्यञ्जनाक्षराणां लेखनं भवति। च छ ज झ ञ ट ठ ड ढ न त ठ द थ न प फ ब भ म य र। रा मध्ये रु रु अस्ति किल? कथं लिखामः? सामान्यम् ऊ चिह्नम् अधः भवति। र र र मध्ये ऊ चिह्नं कुत्र स्थापयामः? अधः, किन्तु र मध्ये मध्ये भवति। यथा उ ऊ लिखामः, ऊ मध्ये कथं भवति? एक आर्क् मध्ये आगच्छति किल? एवं र लिखति, मध्ये एक आर्क् लिखति, तत् रु भवति। तत्र आर्क् एक शून्यं कृत्वा, एक सर्कल कृत्वा आर्क् लिखति, तत् रु रु इति भवति। रु रु। अन्य अक्षरं मध्ये वयम् अधः लिखामः, किन्तु रु रु मध्ये मध्ये भवति चिह्नं। तत्र र अस्ति, मध्ये एक सामान्य आर्क् भवति, तत् रु, ह्रस्वाक्षरं रु, दीर्घाक्षरं रु। र लिखामः, एक चक्रं कृत्वा, एक शून्यं कृत्वा आर्क् लिखामः, रु भवति। अन्यत् सर्वं समानम्। र समाप्तम्। अनन्तरं ल व श ष स ह। ह मध्ये पश्यतु, ह ह इ इ कु उ कृ। एक सि कुत्र? कृ कथं कृतवन्तः? क कृतवन्तः, अतः सि। किन्तु अत्र मध्ये हृदयम् इति वदामः, तत्र ह मध्ये सि, तदेव भेदः। अन्यत् सर्वं समानम् अस्ति। अतः भवन्तः प्रथमं काकाकीकी कं कः पर्यन्तं लिखित्वा उच्चारणसहितं लिखित्वा अभ्यासं कुर्वन्तु। अनन्तरम् अन्यवर्णानाम् अन्य अक्षराणामपि उच्चारणं लेखनं द्वयमपि भवन्तः कुर्वन्तु। इदानीं स्वरसहित व्यञ्जनाक्षरं दृष्टवन्तः। अग्रे संयुक्ताक्षराणि पश्यामः। संयुक्ताक्षरम् इत्युक्ते किम्? व्यञ्जनाक्षरं व्यञ्जनाक्षरं मिनिमं द्वयम् अथवा त्रयं भवति, चतुष्टयं भवति, अधिकम् अनेकं व्यञ्जनाक्षरम्। एकं न, अनेकं भवति। एकं द्वयम्, एकं वा भवति, द्वयं वा भवति, त्रयम् एवम् अनन्तरम् एकस्वराक्षरं सर्वं मिलित्वा वयं संयुक्ताक्षरम् इति वदामः। उदाहरणं पश्यामः।
हस्तः इति अस्ति एकपदं हस्तः। तत्र किं किम् अक्षरम् अस्ति पश्यतु। ह अस्ति, स अस्ति किल, तद् इस् व्यञ्जनाक्षरम् अस्ति। अनन्तरम् इत् व्यञ्जनाक्षरम् अस्ति। अनन्तरम् अह स्वराक्षरम् अस्ति। इस् इत् अह एवम् अत्र इस् इति व्यञ्जनाक्षरम्, इत् इति एकं व्यञ्जनाक्षरम्, अनन्तरं स्वराक्षरं त्रयं मिलित्वा वयं किम् इति वदामः? संयुक्ताक्षरम् इति वदामः। व्यञ्जनाक्षरं व्यञ्जनाक्षरम् अनन्तरं स्वराक्षरं भवति। अतः एवं कथं वयं लिखामः तद् क्रमेण पश्यामः। एकवारं पुनः वदामि। व्यञ्जनाक्षरम् इत्युक्ते पूर्वं वयं जानीमः क, तस्य अधः एकरेखां स्थापयामः, इक् इति वदामः, तादृश उच्चारणं भवति। स लिखामः, अधः रेखां स्थापयामः, इस्, स लिखामः, अधः रेखां स्थापयामः, इत् इति भवति। एतद् व्यञ्जनाक्षरं भवति। एकमेव व्यञ्जनाक्षरं न, एकम् अधिकम् अनेकं व्यञ्जनाक्षरम् अनन्तरं स्वराक्षरं योजयामः, सर्वं मिलित्वा वयं संयुक्ताक्षरम् इति वदामः। हस्तः मध्ये अह इस् इत् अह, इस् इत् अह स्तः, एतद् व्यञ्जनाक्षरम् अस्ति। व्यञ्जन अक्षर लेखनं तस्य उच्चारणं कथं संयुक्ताक्षरं तत् उपयुज्य कथं संयुक्ताक्षरं लिखामः पश्यामः। तत्र विभिन्नमार्गाः अनेकमार्गाः सन्ति। एकम् एकं मार्गं पश्यामः। प्रथम व्यञ्जनाक्षर सौण्ड् निमित्तं प्रथमम् अस्ति स्ट्रोक् मेथड् इति। वयं पूर्वं पठितवन्तः एव। इदानीं क अस्ति, क इक् आ द्वयं योजितम्। इदानीम् इक् एव अस्ति, तदेव व्यञ्जनाक्षरमस्ति। कथं लिखामः? क लिखामः, तस्य अधः एक स्लाण्टिङ्ग् स्ट्रोक् लिखामः, तदेव स्ट्रोक् मेथड्। क तस्य अधः रेखा। अनन्तरं द्वितीयमस्ति टीक् कटिङ्ग् मेथड्। तस्य उदाहरणम् अग्रे पश्यामः। प्रथमं नामानि पश्यामः। द्वितीय मेथड् अस्ति टीक् कटिङ्ग् मेथड्। तृतीयमस्ति डबल् डेक्कर् मेथड्। चतुर्थम् अस्ति वेल्डिङ्ग् मेथड्। अग्रिमम् अस्ति सिम्बल् मेथड्। इतोपि एकमस्ति ट्रान्स्फार्मर्स् मेथड्। शेप्, नूतन शेप् भवति, ट्रान्स्फार्मर्स् मेथड्। एवं षड् मार्गाः सन्ति। उच्चारणनिमित्तं, व्यञ्जन उच्चारणनिमित्तं यथा लिखामः, लेखनस्य मार्गाः। व्यञ्जनस्य उच्चारणं भवति, उच्चारणं समानं, किन्तु एकम् एकम् अक्षरं पश्यामः, तत्र लेखनस्य भेदः भवति। षड् मार्गाः सन्ति। एतद् उपयुज्य एव वयं किं कुर्मः? संयुक्ताक्षरं पठामः। स्ट्रोक् मेथड्, टीक् कटिङ्ग् मेथड्, डबल् डेक्कर् मेथड् एवं पठितवन्तः। वेल्डिङ्ग् मेथड्, सिम्बल् मेथड्, ट्रान्स्फार्मर्स् मेथड् इति षट्। इदानीम् एकम् एकं पश्यामः। प्रथम मेथड् अस्ति स्ट्रोक् मेथड्। पश्यतु। प्रथमं क लिखामः। क मध्ये अ न भवति, अतः इक् इति सौण्ड् आवश्यकम्। इक् इति उच्चारणं कथं कुर्मः? क अधः एक स्ट्रोक्, स्लाण्टिङ्ग् स्ट्रोक् लिखामः, अतः एव स्ट्रोक् मेथड् इति नामकरणम् अस्ति।
रेखा रेखां स्थापयामः। एक उदाहरणं पश्यामः। वा अनन्तरं क तस्य अधः रेखा अस्ति वा, वाक् रेखा पद्धतिः अस्ति। स्ट्रोक् मेथड् रेखा पद्धतिः इति। सामान्यं यदा अन्तिम अक्षरम् अस्ति तत्र एवं प्रयोगं कुर्मः। इदानीं भवान् इति अस्ति। भवान् कथं लिखामः? भवान् न लिखामः, तस्य अधः स्ट्रोक्, तद् इन् इति भवति। भ-वा-इन् भवान् इति भवति। इदानीं स्ट्रोक् मेथड् प्रथमं बेस् लेटर् लिखामः, तस्य अधः एक स्लाण्टिङ्ग् स्ट्रोक् लिखामः, तद् इक् सौण्ड् भवति। इदानीं न इति अस्ति, तस्य अधः एक स्ट्रोक् रेखां स्थापयामः, तस्य उच्चारणं किं भवति? इन्। तत्र अ उच्चारणं न भवति। इदानीम् उदाहरणं भ-वा-इन् भवान् इति आगच्छति। भवान् एतत् प्रथम मेथड् अस्ति, स्ट्रोक् मेथड् रेखा पद्धतिः। इदानीं द्वितीय मेथड् पश्यामः, टी कटिङ्ग् मेथड्। टी कटिङ्ग् मेथड् इदानीं च अस्ति। इदानीं पश्यतु, अत्र रक्तवर्णः अस्ति, तद् विना अन्यत् सर्वम् अक्षरं पश्यतु। तत्र दक्षिणभागे टी अस्ति। टी निष्कासनं करोति। इफ् यू रिमूव् दट् टी पोर्शन, द रिमैनिङ्ग् पोर्शन इस् व्यञ्जनाक्षरं भवति। इदानीं च लिखामः, च पूर्णं लिखामः। टी रिमूव् कुर्मः 20 minutes. इदानीं किं भवति? तस्य उच्चारणम् इच् इति भवति। च तस्य टी पोर्शन कट् करोति, तदा तस्य उच्चारणम् इच् अ न भवति। अतः द्वितीय मेथड् टी कटिङ्ग् मेथड्। एक उदाहरणं पश्यामः। ग इदानीं च हाफ् अस्ति, तद् टी नास्ति, इच् अनन्तरं छ ति गच्छति। गच्छति एवं द्वितीय मेथड् अस्ति टी कटिङ्ग् मेथड्। अत्र रक्तवर्णं विना अन्यत् सर्वं टी कटिङ्ग् मेथड् मध्ये भवति। एक्सेप्शनल् केस् अस्ति। सामान्यम् उपरि अस्ति चेत्, टी उपरि अस्ति तत्र न आगच्छति। सामान्यं दक्षिणभागे टी यत्र अस्ति तत्रैव भवति टी कटिङ्ग् मेथड्। किन्तु छ इति चवर्गस्य द्वितीयाक्षरमस्ति किल, तत्र उपरि टी अस्ति, अतः एतद् एक्सेप्शनल् केस् अस्ति। तत्रापि टी कटिङ्ग् मेथड् साध्यं भवति। तदपि वयं स्मरामः। छ मध्ये उपरि टी अस्ति, तत् निष्कासनं करोति, इच्छ इति तस्य उच्चारणं भवति। इदानीं पद्धतिद्वयं दृष्टवन्तः। तृतीयम् अस्ति डबल डेकर मेथड। एक यानं पश्यति, सामान्यं मुम्बै मध्ये सहजतया पश्यामः, एकमेव यानम्, एकयानस्य उपरि अन्ययानं भवति, तद् डबल डेकर इति वदन्ति। एवमेव एकस्य अक्षरस्य अधः उपरि एकम्, अधः एकम्, एवम् एकस्य अक्षरस्य अधः अन्य अक्षरं लिखामः। उपरि अक्षरमस्ति किल, तद् व्यञ्जनाक्षरं भवति, तस्य उच्चारणं व्यञ्जनाक्षर उच्चारणं भवति। इदानीम् इक् वा प्रथमं क लिखामः, क लिखामः, तस्य अधः वा लिखामः। उपरि क, अधः वा, कवा इति न उच्चारणं न भवति। उपरि अक्षरमस्ति, तस्य उच्चारणम् इक्
व्यञ्जन उच्चारणं भवति इक् अधः यदस्ति तद् व अतः इक् व क्व इक् व क्व इदानीम् अन्यम् एकम् उदाहरणं पश्यामः ट अस्ति इट् ट इट्ट इदानीम् उपरि एक अक्षरं ट तस्य अधः एकम् अक्षरं ट द्वयं लिखति उपरि अक्षरं व्यञ्जनाक्षरं भवति इट् इति उच्चारणं भवति तस्य अधः अस्ति ट इट्ट एकं पदमस्ति अट्टहासः इति अट्टहासः अटटहासः न कथम् उच्चारणं कुर्मः उपरि अक्षरम् अस्ति इट् अधः ट अस्ति ट अट्टहासः हासः नाम लाफिङ्ग् किल मन्दहासः जेंटल् स्मैल् अस्ति मन्दहासः इति वदामः तस्य एक्स्ट्रीम् अस्ति अट्टहासः बहु उच्चैः हासं कुर्मः मन्दम् इति वदामः मन्दहासः उच्चैः इति वदामः उच्चैः हासं करोति अट्टहासः अत्र इट्ट डबल डेकर मेथड थर्ड मेथड उपरि अधस्तन लेखन पद्धतिः अस्ति इदानीं चतुर्थ मेथड पश्यामः वेल्डिंग मेथड अक्षरद्वयं वयं योजयामः तदेव वेल्डिंग मेथड इति वदामः योगपद्धतिः इदानीं द इद् इति अस्ति अनन्तरं म अस्ति इद् म कथं योजयामः पश्यतु द अस्ति तस्य अधस्तन भागः अस्ति किल तद् अनन्तरं म द्वयं वयं योजयामः द अपि लिखामः किन्तु तत्र किञ्चित् अवशिष्टं भवति तत्र रेखामध्ये म अपि योजयामः म अपि योजयामः एतदेव इद्म इद्म इति भवति इद्म एकं पुष्पमस्ति पद्मम् इति वदामः तत्र प इद्म इं पद्मम् तत्र अक्षरद्वयं वेल्ड् कृतवन्तः अतः वेल्डिङ्ग् मेथड् द्वयोः अक्षरयोः योगः अक्षरद्वयं वयं योजितवन्तः इदानीम् अन्यम् एकम् उदाहरणं पश्यामः द इद् अनन्तरं य इद् य द अत्र कर्पर्यन्तं भवति अनन्तरं या मध्ये एक उपरि एक अस्ति किल तत् कट् कुर्मः अत्र अवशिष्टं द रिमैनिङ्ग् पोर्शन् वि जायिन् एतदेव इद् य द्य वर्गे पठितवन्तः अद्य इति पठितवन्तः अद्य अद्य कः वासरः इति अद्य इद् य अद्य अत्र वेल्डिङ्ग् मेथड् अस्ति अक्षरद्वयं वयं योजयामः अग्रिम मेथड् पश्यामः चिह्नं वेल्डिङ्ग् मेथड् मध्ये इतोपि एकमस्ति इह् य ह्य वयम् अद्य श्वः परश्वः अद्य ह्यः पठितवन्तः किल इह् य ह्य इह् य कथं लिखामः मध्ये हकारस्य मध्ये या योजय लिखामः कारणं या दसी शेप् अस्ति तत्र अतः तद् योजयित्वा वयं लिखामः प्रथमम् अस्ति इह् अनन्तरं या अतः ह्य इति भवति इह् य ह्य एकविसर्गं योजयति किं भवति ह्यः अद्य ह्यः इति वदामः अद्य रविवासरः ह्यः शनिवासरः ह्य इह् य ह्य इदानीं वेल्डिङ्ग् मेथड् दृष्टवन्तः अग्रिमम् अस्ति
सिंबल मेथड। इदानीम् एकैकस्य एक सिंबल अस्ति। पश्यतु, इदानीम् इश् षकारम् अस्ति, तस्य कथं भवति चिह्नम्? एक स्मॉल एस्, तत्र कर् न भवति, तत्र एक टी, स्मॉल एस् अस्ति, तत्र कर् भवति किल, तत्र एक टी स्थापयामः। अनन्तरम् इर् निमित्तम् एक सी सिंबल, एबीसी सी लिखामः। अनन्तरम् एक व्यञ्जनाक्षर अनन्तरं यदा र भवति, र निमित्तम् एक स्लाण्टिङ्ग् स्ट्रोक् मध्ये, अक्षरस्य मध्ये स्थापयामः। अनन्तरम् इक् इत् आ इक्त, इत् इत् आ इत्त इति लिखामः। कथम् इति इदानीं क्रमेण पश्यामः। इश्, अनन्तरम् इश् व श्व, अनन्तरं विसर्गः श्वः, अद्य ह्यः श्वः, इश् व श्व, विसर्गः श्वः इति अस्ति। इश् निमित्तं स्मॉल एस्, तत्र एक बेण्ड् भवति किल, बेण्ड् न भवति, तत्र टी स्थापयामः, तस्य अधः वा स्थापयामः, तदेव श्वः। कथं पश्यामः? इश् इव् अः, इश् इव् अः अस्ति, अत्र इश् निमित्तं सिंबल भवति स्मॉल एस् टी, अनन्तरं व अधः अस्ति, इव् अ व, अनन्तरं विसर्गः वः श्वः इति भवति। उदाहरणम्। अग्रिमम् अन्यम् एकम् उदाहरणम् अस्ति। इश् वः अश्वः, अश्वः नाम हॉर्स, वयं जानीमः। अश्वः सिंबल मेथड मध्ये यस् इश् निमित्तं सिंबल दृष्टवन्तः। अग्रिमम् आश्रमः इति भवति, तत्रापि इश् अस्ति, र, अत्र व्यञ्जनाक्षरम् अनन्तरं यदा र आगच्छति, तत्र वामभागे एक स्लाण्टिङ्ग् स्ट्रोक्, अक्षरस्य मध्यभागे, वामतः लेफ्ट हैंड साइड मिडल ऑफ द लेटर एक स्लाण्टिङ्ग् स्ट्रोक् भवति। तस्य स्लाण्टिङ्ग् स्ट्रोक् अस्ति किल, रेखायाः उच्चारणं र उच्चारणं भवति। इश् र श्र, आश्रमः, अत्र आश्रमः इति भवति। अतः इश् तस्य उच्चारणं चिह्नमस्ति आ, इश् इर् आ र, अनन्तरं मः। इश् इर् आ कथं लिखामः? इश् निमित्तं चिह्नं स्मॉल एस्, अनन्तरं टी, अनन्तरं र निमित्तं किं कुर्मः? वामभागे एक स्लाण्टिङ्ग् मिडल ऑफ द लेटर, मध्ये अक्षरस्य मध्ये एक स्लाण्टिङ्ग् स्ट्रोक् कुर्मः, तदेव र सौण्ड् भवति। इश् र श्र, आश्रमः इति भवति। इदानीम् आश्रमः, आश्रमः। अग्रिमम् अस्ति इर्, इर् निमित्तम् एक सिंबल अस्ति, सी सिंबल। सी सिंबल कथं लिखामः? एकम् अक्षरम् अस्ति, इदानीं सूर्यः, तत्र इर् आगच्छति, उ इर् य विसर्गः। इर् अनन्तरं यद् अक्षरम् अस्ति, नेक्स्ट टू इर् sound, above that letter we have to put the C mark. सु इर् अनन्तरम् इ, सो इ उपरि सी भवति, अनन्तरम् आ योजयति य, सु इर् यः। सो
above ya, we have to put that C mark. While reading, so first we read that C mark as ir and then yaha, suryaha. Ir chinnam, ir uchcharana anantaram yat aksharam asti tasya aksharasya upari C chinnam स्थापयामः. तस्य उच्चारणम् इर् भवति. सु इर् यः सूर्यः. व्यञ्जनाक्षरम् अग्रिमम् अस्ति र. र पूर्वम् एकं व्यञ्जनाक्षरम् अस्ति. तदा व्यञ्जनाक्षरं र काम्बिनेशन् यदा भवति तदा अक्षरस्य वामभागे मध्ये एक स्लांटिंग स्ट्रोक लिखामः. उदाहरणं पश्यतु. चक्रम च क अस्ति. इक् इर् आ र. अतः क लिखामः. तस्य वामभागे मध्ये एक स्लांटिंग स्ट्रोक. लेफ्ट हैंड साइड middle of the letter we put the slanting stroke. उच्चारणं स्लांटिंग स्ट्रोक उच्चारणं किं भवति? र भवति. इक्र क्रा इति भवति. चक्रम. अतः र अस्ति. तस्य चिह्नं किं भवति? केवलं र अस्ति, चिह्नं न भवति. र पूर्वम् एक व्यञ्जनाक्षरम् अनन्तरं र अस्ति. तदा र निमित्तम् एक चिह्नं भवति. एक slanting stroke. कुत्र लिखामः? There we have to put that symbol. We have to put the symbol in left hand side, middle of the letter. अन्यम् एकम् उदाहरणं पश्यतु. समुद्रः. स मु द्र. द अस्ति. तत्र मध्ये वयम् एक स्लांटिंग स्ट्रोक अनन्तरं विसर्गः. समुद्रः. इदानीम् अग्रिमम् अस्ति इत् र. एतत् त्र अस्ति. एक उल्टा के. टी लिखामः, उल्टा के लिखामः. के अस्ति. तद् उल्टा के उपरि रेखा. एतद् त्र इति एतस्य सिम्बल् भवति. अत्र इति वदामः वर्गे. अत्र तत्र कुत्र. अत्र तत्र त्र तत्र त इत् इर् आ तत्र. अतः तत्र. एवमेव अत्र तत्र कुत्र सर्वत्र त्र इति. अतः त्र इति चेत् परन्तु उल्टा के भवति, उपरि रेखा भवति. एतत् त्र सिम्बल् भवति. अग्रिमं पश्यामः. इक् इत् आ इक्त इति. कथं लिखामः? स्मॉल एम लिखामः. मध्ये टी लिखामः. अनन्तरं वामभागे लेफ्ट हैंड साइड शयनरेखा. एम उपरि एक शयनरेखा. पूर्णं न भवति. ओन्ली इन द लेफ्ट हैंड साइड एक शयनरेखा भवति. एतस्य उच्चारणं किं भवति? इक्त इक्त इक्त. उदाहरणं पश्यामः. भक्तः. भ इक्तः भक्तः. इक्त कथं लिखामः? स्मॉल एम लिखामः. मध्ये टी लिखामः. वामभागे शयनरेखां स्थापयामः. एतदेव इक्त. उदाहरणं किं? भक्तः भक्तः. इदानीम् अग्रिमं पश्यामः. इत् इत् आ इत्त इत्त. कथं लिखामः? त लिखामः.
वामभागे एक शयनरेखां लिखामः उच्चारणं किं भवति इत्त इति भवति इत्त इति इदानीं चित्तं वित्तं सर्वं वदामः उत्तमं वर्गे भवान् सम्यक् सम्भाषणं करोति अध्यापकः अध्यापिका किं वदति उत्तमम् इति वदति उत्तमम् उ इत्त म इम् उत्तमम् इत्त कथं लिखामः अनन्तरं वामभागे तस्य उपरि एक शयनरेखां स्थापयामः तदेव इत्त उदाहरणम् उत्तमम् उत्तमं पठितवन्तः इदानीम् अग्रिमं पश्यामः ट्रान्स्फार्मर्स् मेथड् अक्षरस्य स्वरूपं पूर्णं भिन्नं भवति रिसम्ब्लेन्स् एव न भवति किं किम् अक्षरमिति तत्र वयं ज्ञातुं न शक्नुमः यु आर् अनेबल् टु ऐडेण्टिफै दि लेटर्स् बिकास् we get a new shape of letter. उदाहरणम् इक् इश् अ इश श इक् श क्ष क्ष वृक्षः क्ष नक्षत्रं क्ष अक्षरं क्ष तत्र किं किम् अक्षरमस्ति इक् अस्ति इश् अस्ति अ अस्ति सर्वं योजयित्वा तस्य पश्यतु क रिसम्ब्लेन्स् नास्ति श रिसम्ब्लेन्स् नास्ति अतः एतत् न्यू शेप् अस्ति अतः एतत् अन्तिम मेथड् अस्ति क्ष ट्रान्स्फार्मर्स् मेथड् क्ष इतोपि एकम् एतस्य लेखनं कथं पश्यामः एक चन्द्र अर्धचन्द्रः अनन्तरम् एक शून्यम् अनन्तरं तृतीय लेटर् द थर्ड लेटर् द अनन्तरम् एक टी एव क्ष क्षलेखनं कथम् एक अर्धचन्द्रः अनन्तरम् एक शून्यम् अथवा चक्रम् अनन्तरं थर्ड लेटर् द तृतीय अक्षरं द अनन्तरं टी एतदेव क्ष उदाहरणं पश्यामः अक्षरम् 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 अन्यम् उदाहरणमस्ति अन्य उदाहरणं नक्षत्रं नक्षत्रं नक्षत्रम् अक्षरं नक्षत्रं क्ष इक् इश् अ क्ष इदानीम् अग्रिमम् अक्षरं पश्यामः ञ इज् चवर्गस्य तृतीयाक्षरं चवर्गस्य पञ्चमाक्षरम् अनन्तरम् आ यदा योजयति तदा तस्य उच्चारणं ज्ञ इति भवति ज्ञ इज्ज्ञ इति उच्चारणं न भवति ज्ञ योजयित्वा ज्ञ इति उच्चारणं भवति कथं लिखामः टी लिखति मध्ये वामभागे एक शयनरेखां भवति अनन्तरं तत्र एक सी अनन्तरम् एक टै पुच्छम् एवं लिखति तदेव ज्ञ कथं लिखामः टी लिखामः वामभागे किं भवति एक शयनरेखा भवति मध्ये टी मध्ये वामभागे एक शयनरेखा अनन्तरं सी उल्टा सी भवति अनन्तरम् एक पुच्छम् एक टेल् उल्टा सी टेल् भवति एतदेव ज्ञ ज्ञ इति भवति ज्ञ तस्य उदाहरणं पश्यामः भवन्तः सर्वं विज्ञानं पठन्ति IIT मध्ये
विज्ञानम् विज्ञानस्य विषये ज्ञानम् अस्ति ज्ञानं ज्ञानं विज्ञानं तत्र ज्ञ तत्र दीर्घाक्षरं ज्ञा इति आगच्छति ज्ञानी विज्ञानी ज्ञानमस्ति ज्ञानी विज्ञान ज्ञानमस्ति विज्ञानी इति वदामि तत्र तत्र एंटायर लेटर न्यू शेप अस्ति completely changed the shape is completely changed ksha and nya evam षड् मार्गाः सन्ति तत्सर्वं संयुक्ताक्षरलेखनसन्दर्भे बहु उपयोगं भवति एतदर्थम् अहं पुस्तकद्वयं वदामि प्रदर्शयामि तदा भवन्तः ज्ञातुं शक्नुवन्ति एकं तु सुलेखावली इति एकं पुस्तकम् अनन्तरम् एकं पुस्तकमस्ति सुलेखावली इति एकं पुस्तकं संस्कृतभारत्याः पुस्तकमस्ति सुलेखावली एतस्य पुस्तकस्य उपयोगं कुर्वन्तु अत्र अक्षर अभ्यासार्थं तत्र बहु उदाहरणानि सन्ति वयं लेखन अभ्यासं कर्तुं शक्नुमः so we can practice the letters vowels consonants everything we can practice by using this book one more book Lalita Bodhini संस्कृत भारत्याः पुस्तकम् अस्ति Lalita Bodhini एतस्य पुस्तकस्य उपयोगेन वयं संयुक्ताक्षरं सर्वं अनन्तरं लघु लघु पदं वर्ड्स वयं पठामः लिखामः अतः अक्षर पठनार्थम् अक्षर अभ्यासार्थं पुस्तकद्वयम् एकं सुलेखावली इति पुस्तकं सुलेखावली द्वितीयं पुस्तकमस्ति ललिता बोधिनी कृपया भवन्तः द्वयो पुस्तकद्वयं परिशीलयन्तु तद्वारा अभ्यासं कुर्वन्तु अस्तु महान् सन्तोषः अस्ति एतत् सर्वं साध्यं वा शीघ्रम् अक्षरपठनं तद्वारा पदलेखनं वाक्यलेखनं संस्कृतेन सम्भाषणं तत्सर्वं साध्यमस्ति वा कथं साध्यं तदर्थम् अहम् एकां कथां वदामि कथां शृणुमः एकः मुनिवरः अस्ति एकः मुनिवरः अस्ति मुनिवरः यत् वदति तत् सत्यं भवति तस्य वाक्यं सत्यं वाक्यं भवति असत्यं न भवति एकः चिन्तयति अहं मुनिवरस्य वाक्यम् असत्यं करोमि इति चिन्तयति अतः हस्ते एक हस्तः अस्ति हस्ते एक पक्षी अस्ति हस्ते पक्षी अस्ति खगः अस्ति खगं पक्षिणं स्वीकरोति मुनिवरस्य पुरतः गच्छति इदानीं मुनिवरस्य समीपम् एकं प्रश्नं पृच्छति हे मुनिवर मम हस्ते किम् अस्ति भवान् वदतु पृच्छति मुनिवरः एकक्षणं ध्यानं करोति वदति हे मनुष्य भवतः हस्ते एक पक्षी अस्ति ओ सत्यम् उत्तमम् अस्ति पुनः द्वितीयं प्रश्नं पृच्छति हे मुनिवर मम हस्ते पक्षी अस्ति सत्यं खगः अस्ति सत्यं पुरुषपक्षी वा स्त्रीपक्षी वा पृच्छति इदानीं मुनिवरः एकक्षणं ध्यानं करोति वदति हे महोदय भवतः हस्ते एक स्त्रीपक्षी अस्ति वदति
सत्यम्। इदानीं सः तृतीयं प्रश्नं पृच्छति। हे मुनिवर, मम हस्ते स्त्रीपक्षी अस्ति, जीवति वा न वा पृच्छति। इदानीं पश्यतु, मुनिवरस्य उत्तरं जीवति अथवा न जीवति, अन्य ऑप्शन नास्ति। अतः सः चिन्तयति, अहं पृच्छामि, मम हस्ते पुरुष स्त्रीपक्षी अस्ति, जीवति वा न वा। मुनिवरः जीवति इति वदति, तदा अहं किं करोमि? निष्पीडनं करोमि, पक्षी न जीवति। तस्य वाक्यं, मुनिवरस्य वाक्यम् असत्यं भवति। न जीवति इति वदति, पश्यतु जीवति, अतः तस्य मुनिवरस्य वाक्यम् असत्यं भवति। अतः सः पृच्छति, हे मुनिवर, मम हस्ते स्त्रीपक्षी अस्ति, जीवति वा न वा पृच्छति। तदा मुनिवरः वदति, भवतः हस्ते स्त्रीपक्षी अस्ति, पक्षी जीवति वा न वा तत् भवतः हस्ते अस्ति, भवतः हस्ते अस्ति। कुत्र अस्ति? भवतः हस्ते अस्ति। एवमेव संस्कृतेन सम्भाषणं, संस्कृतलेखनं, संस्कृतपुस्तकपठनं सर्वं साध्यं। कदा साध्यं भवति? साध्यं कुत्र अस्ति? अस्माकं हस्ते अस्ति। यदि वयं निरन्तरं पठामः, श्रद्धया पठामः, भक्त्या पठामः, तदा सर्वं साध्यं भवति। तत्सर्वम् अस्माकं हस्ते अस्ति। भवन्तः सर्वे बहु श्रद्धया पठन्ति, अतः भवन्तः निश्चयेन संस्कृतेन लिखन्ति, संस्कृतेन पठन्ति, संस्कृत उच्चारणं सम्यक् कुर्वन्ति, संस्कृतेन सम्भाषणं सम्यक् कुर्वन्ति। अग्रे अपि भवन्तः संस्कृतं पठिष्यन्ति। तदर्थं मम पूर्वमेव अभिनन्दनानि। श्रद्धावान् लभते ज्ञानम् इति भगवद्गीतायां भगवान् वदति। एवमेव भवन्तः सर्वे संस्कृतं श्रद्धया पठन्ति, अतः संस्कृतज्ञानं निश्चयेन भवति, शास्त्रज्ञानं निश्चयेन भवति। तेन ज्ञानेन अस्माकं जीवनं परिष्कृतं जीवनं भवति, आनन्दमय जीवनं भवति। सर्वे आनन्दसागरे निमज्जन्तु इति प्रार्थनां कृत्वा विरमामि। संस्कृतं जगतु भारतं। नमस्कारः।